नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भ्वादिप्रकरण पाठे सर्वेषां भवतां श्रोतॄणां हार्दिकं स्वागतम् अस्ति। अद्य षोडशाधिकशततमः पाठः अस्ति। विगते पाठे चमु धातोः अदनार्थकस्य रूपाणि उक्तानि। तस्य शीति प्रत्यये परतः आङ् पूर्वकस्य आङि चम इति वक्तव्यम् इति वार्तिक साहाय्येन स्थिबु क्लमु चमां शीति इति सूत्रेण दीर्घो भवति अकारस्य आकारः। अतः लटि आचामति इति रूपं भवति। लोटि आचामतु, लङि आचामत्, विधिलिङि आचामेत्। एतेषु एव लकारेषु षित् प्रत्ययः अस्ति। शप् तस्मिन् परतः दीर्घो भवति। अन्येषु लकारेषु दीर्घस्य प्रसंगो नास्ति। चम धातोः रूपाणि सर्वाणि निगदितानि आङ् पूर्वकस्यापि निरुपसर्गस्यापि आङ् भिन्नोपसर्गस्यापि विचमति इत्यादीनि रूपाणि। अग्रे छम धातोः रूपाणि वक्तव्यानि। छम धातोः रूपाणि लटि छमति छमतः छमन्ति, लिटि चच्छाम चच्छमतुः चच्छमुः, लुटि छमिता छमितारौ छमितारः, लिटि छमिष्यति छमिष्यतः छमिष्यन्ति, लोटि छमतु छमतात् छमतां छमन्तु, लङि अच्छमत् अच्छमताम् अच्छमन्, विधिलिङि छमेत् छमेतां छमेयुः, आशीर्लिङि छम्यात् छम्यास्तां छम्यासुः, लुङि अच्छमीत् अच्छमिष्टां अच्छमिषुः। मान्तत्वात् उपधायाः आकारस्य अतो हलादेर् लघोः इति वृद्धिर् न भवति। लिङि अच्छमिष्यत्। अग्रे जम धातुः अस्ति। तथैव रूपाणि लटि जमति, लिटि जजाम जेमतुः जेमुः, लुटि जमिता, लिटि जमिष्यति, लोटि जमतु, लङि अजमत्। जम धातोः रूपाणि लटि जमति, लिटि जजाम जेमतुः जेमुः। अत्र एत्वाभ्यास लोपो भवतः। लुटि जमिता, लिटि जमिष्यति, लोटि जमतु जमतात् जमतां जमन्तु, जम जमतात् जमतं जमत, जमानि जमाव जमाम, लङि अजमत्, विधिलिङि जमेत्, आशीर्लिङि जम्यात्, लुङि अजमीत्। मान्तत्वात् न उपधा वृत्तिः, लिङि अजमिष्यत्। अग्रे झम धातुः वर्तते। लटि झमति, लिटि जझाम जझमतुः जझमुः। अत्र लिङ्निमित्तका देशात् अभ्यासे चर्चा इति जस्त्वभिधानात् न भवतः एत्वाभ्यास लोपौ। लुटि झमिता, लिटि झमिष्यति, लोटि झमतु, लङि अझमत्, विधिलिङि झमेत्, आशीर्लिङि झम्यात्, लुङि अझमीत्, लिङि अझमिष्यत्। जिमिं केचित् पठन्ति। केचित् आचार्याः अत्र अदनार्थकेषु धातुषु मध्ये जिमिं धातुम् अपि पठन्ति। तस्य जिम धातुः रूपाणि लघुपधत्वात् उपधागुणे लटि जेमति, लिटि जिजेम जिजिमतुः जिजिमुः, लुटि जेमिता, लिटि जेमिष्यति, लोटि जेमतु, लङि अजेमत्, विधिलिङि जेमेत्, आशीर्लिङि जिम्यात्, लुङि अजेमीत्, लिङि अजेमिष्यत्। अस्य धातोः प्रयोगः हिंदी भाषायां भवति। जीमना, जिमाते हैं, जीमने जाते हैं, जिम रहे हैं,
अस्यैव धातोः प्रयोगः अस्ति हिंदी भाषायाम्। अग्रे क्रमु पाद विक्षेपे, पाद विक्षेपे पादन्यासे चलने क्रमु धातुः वर्तते। अयमपि उदित, उदित्वात् उदितो वा इति विकल्पः। अस्य धातोः लटि द्विविधानि रूपाणि भवन्ति। यतो हि कर्तरि शप् इति प्राप्तं शपं बाधित्वा अत्र उच्यमानेन सूत्रेण विकल्पेन श्यन विकरणो भवति। पक्षे शप अपि भवति, अतः श्यन विकरण विशिष्टम् एकं रूपं, शप विकरण विशिष्टं द्वितीयं रूपं। द्वयोः अपि विकरणयोः परतः धातोः अकारस्य दीर्घोऽपि भवति, तदर्थं सूत्रद्वयं वर्तते, ते उच्येते। श्यन विधायकं सूत्रमस्ति वा भ्राशब् भ्लाशब् भ्रमु क्रमु क्लमु त्रसेत् त्रुटि लशः। भ्राशेत्यादि एकं पदं, पंचम एकवचनान्तं वा इति अव्ययम्। अत्र सूत्रे श्यन् इति पदम् अनुवर्तनीयं दिवादिभ्यः श्यन् इति सूत्रात्। कर्तरि शप् इति सूत्रात् कर्तरि इति पदम् अनुवर्तनीयं। सार्वधातुके यक् इति सूत्रात् सार्वधातुके इति पदम् अनुवर्तनीयम्। ततः सूत्रस्य अस्य अर्थो भवति एभ्यः भ्राशादिभ्यः, भ्राश धातोः, भ्लाश धातोः, भ्रमु धातोः, क्रमु धातोः, क्लमु धातोः, त्रसि धातोः, त्रुटि धातोः, लश धातोश्च किं भवति? कर्त्रर्थे सार्वधातुके परे श्यन् वा भवति शपं बाधित्वा। कर्तरि अर्थे यः लकारः तदादेशः यः सार्वधातुक संज्ञकः प्रत्ययः तिंशित सार्वधातुकम् इति सूत्रेण तिङां सार्वधातुक संज्ञा अस्ति। तस्मिन् प्रत्यये परतः शपं बाधित्वा अनेन सूत्रेण विकल्पेन श्यन् प्रत्ययो भवति। पक्षे शप अपि भवति। क्रमधातुः अस्ति, क्रमधातुः पाठः अत्र सूत्रे विद्यते। प्रथमः भ्राश धातुः अस्ति, टु भ्राश्री दीप्तौ आत्मनेपदी वर्तते अयम्। भ्लाश धातुः टु भ्लाश्री दीप्तौ सहैव पठितौ उभावपि धातु धातुपाठे। एतौ धातु आत्मनेपदिनौ वर्तेते। श्यन् विकल्पेन भवति, अतः अनयोः धातोः रूपाणि भवन्ति भ्राष्यते भ्राषते, भ्लाष्यते भ्लाषते। एतौ उभावपि धातु अस्मिन्नेव भ्वादौ एव प्रकरणे वर्तेते। ततः वर्तते भ्रमु धातुः। अयं धातुः भ्वादौ अपि अस्ति, दिवादौ अपि अस्ति। भ्वादौ अस्ति भ्रमुचलने, तस्य नित्यं शपं बाधित्वा विकल्पेन श्यनि भ्रम्यति इति एकं रूपं, भ्रमति इति द्वितीयं रूपं। रूपद्वयं जातं, भ्रम्यति भ्रमति। शनि प्रत्यये भ्रम्यति, शपि प्रत्यये भ्रमति इति रूपम्। अवगतम्? यश्च भ्रमु अनवस्थाने इति दिवादौ वर्तते, सः दिवाद्यन्तरगणः यः शमादिगणः तस्मिन् वर्तते, शमाद्यन्तर्गतः वर्तते। भ्वादौ अंतर्गणः वर्तते शमादिः। तेषां धातूनां शमामष्टानां दीर्घः श्यनि इति सूत्रेण शनि प्रत्यये परतः दीर्घो भवति। अतः भ्रम धातोः
शनि प्रत्यये भ्रमु अनवस्थाने इति यः भ्वादिः तस्मात् धातोः शनि प्रत्यये किं भवति समामष्टानां दीर्घः शनि इति सूत्रेण अकारस्य दीर्घो भवति दिवादौ वादौ न भवति वादौ यः भ्रम धातुः सः समादिः नास्ति अतः तस्य तु भ्रम्यति इति रूपम् दिवादौ यः भ्रम धातुः तस्य दीर्घे कृते भ्राम्यति इति रूपम् अशपितु तत्रापि भ्रमति एवं च रूप त्रैविध्यं जातम् भ्राम्यति भ्रमति भ्रम्यति इति त्रिविधानि रूपाणि भवन्ति सार्वधातुकेषु लकारेषु लट् लोट् लङ् विधिलिङ् एतेषु अग्रे क्रमुधातुः वर्तते अत्रैव क्रमुधातुः उच्यते क्रमुपादविक्षेपे तस्य धातोः रूपद्वयं भविष्यति क्राम्यति क्रामति अस्य शनि अपि दीर्घो भवति शपि अपि दीर्घो भवति सूत्रम् इदानीम् एव अग्रेवच उच्यते भ्रमुधातोः अनन्तरं क्रमुधातुः क्रमुधातोः अनन्तरं क्लमुधातुः अस्ति क्लमु ग्लानौ वर्तते अस्य धातोः शनि क्लाम्यति शपि क्लामति इति रूपद्वयं भवति अस्यापि धातोः अकारस्य शनि परे अपि शपि परे अपि दीर्घो भवति पूर्वम् उक्तेन सूत्रेण किं सूत्रम् उक्तं ष्ठिभू क्लमु चमां शिति तत्र क्लम धातुः वर्तते शिति प्रत्यये शनि परे शिति प्रत्यये शपि परे अपि क्लम धातुः अकारस्य दीर्घो भवति अतः शनि रूपं भवति क्लाम्यति शपि रूपं भवति क्लामति ग्लानौ अर्थे वर्तते अयं धातुः क्लमु ग्लानौ अनन्तरं त्रसि धातुः अस्ति त्रसी उद्वेगे तस्य शन् विकल्पेन भवति शनि त्रस्यति अस्य दीर्घो नास्ति शपि त्रसति द्विविधं रूपं त्रसि धातोः अनन्तरं त्रुट धातुः वर्तते त्रुटच्छेदने अयं धातुः पठितः तुदादौ अतः शनः अभावे पक्षे शः विकरणो भवति शनि प्रत्यये त्रुट्यति इति रूपं शनः अभावे श प्रत्यये त्रुटति इति रूपं श विकरणस्य ङित्वात् सार्वधातुकमपित् इति सूत्रेण अपित् सार्वधातुकं ङिद्वत् शस्य ङित्वात् उपधा गुणो न भवति यदि भ्वादौ स्यात् तर्हि शपि प्रत्यये गुणः स्यात् त्रोटेति इति रूपं स्यात् किन्तु तुदादौ पाठेन श प्रत्यये स्वप्रत्ययस्य ङित्वात् गुणाभावे त्रुटति इति रूपं भवति एवं च त्रुट्यति त्रुटति इति रूपद्वयम् लश धातुः कान्तौ वर्तते लश कान्तौ तस्य शनि लश्यति शपि लशति अयं द्वादौ वर्तते सूत्रार्थः अवगतः भ्राशादिभ्यः धातुभ्यः यत्र शप नित्यं प्राप्तः तत्र शपं बाधित्वा विकल्पेन शन भवति अप्राप्तः शन विधीयते यत्र शन एव नित्यं प्राप्तः दिवादौ ये धातवः तेषु नित्यं शन प्राप्तः तत्र नित्यं प्राप्तं शनं बाधित्वा अनेन विकल्पेन शन विधीयते एवं च इदं प्राप्ता प्राप्त विभाषा वर्तते प्राप्ते अपि नित्ये शनि प्राप्ते अपि विभाषा अप्राप्ते शनि अपि विभाषा वर्तते भवतु तर्हि एतेषु पठितेषु भ्राशादिषु धातुषु क्रम धातुः वर्तते अयं प्रकरण प्राप्तः धातुः अस्ति क्रमुपाद विक्षेपे तस्य धातोः विकल्पेन शनि पक्षे शपि क्रम य शनि य अवशिष्यते क्रम य ति शपि क्रम अ ति उभयत्रापि प्रयोगे धातोः अकारस्य दीर्घार्थं सूत्रं वर्तते क्रमः परस्मैपदेषु अत्र सूत्रे
स्थिबु क्लमु चमाम शिति इति सूत्रात् शिति इति पदम अनुवर्तनीयम्। क्षमामष्टानां दीर्घः स्यनि इति सूत्रात् दीर्घः इति पदम अनुवर्तनीयम्। दीर्घश्रुत्या अचः इति षष्ठ्यन्तं पदम आगमिष्यति। तर्हि सूत्रस्य अर्थो भवति क्रमेर दीर्घः स्यात्। क्रम धातोः यः अच् अकारः तस्य अकारस्य स्थाने दीर्घः आकार आदेशो भवति। कुत्र भवति? तो परस्मैपदेषु सूत्रे वर्तते। परस्मैपदेषु वा शिति इति पदम अनुवृत्तम्। तो परस्मैपद परे शिति परे परस्मै पदम परम यस्मात् तादृशः यः शित् तस्मिन् शिति परे धातोः परः शित् स्यात् प्रत्ययः। शितः प्रत्ययात् परः परस्मैपदं स्यात्। आत्मनेपदे न भवति, परस्मैपदे प्रत्यये परतः एव भवति। अत्र क्रम यति क्रम अति अस्याम् अवस्थायाम् उभयोः अपि प्रयोगयोः क्रमः परस्मैपदेषु इति सूत्रेण शित् प्रत्ययः श्यन् शप् उभावपि स्तः। ततः परं तिवादिः प्रत्ययः सार्वधातुक संज्ञकः अस्ति। अतः सार्वधातुकं यत् तिवादी तत्परः यः शित् श्यन् वा शप वा तयोः उभयोः अपि परतः धातोः अकारस्य दीर्घादेशो भवति। दीर्घे कृते रूपं जायते क्राम्यति सम्मेलने क्राम्यति, क्राम अति सम्मेलने क्रामति। एवं च लटि रूपाणि शनि प्रत्यये क्राम्यति क्राम्यतः क्राम्यन्ति, क्राम्यसि क्राम्यथः क्राम्यथ, क्राम्यामि क्राम्यावः क्राम्यामः। शपि प्रत्यये क्रामति क्रामतः क्रामन्ति, क्रामसि क्रामथः क्रामथः, क्रामामि क्रामावः क्रामामः। एवमेव लोटि सार्वधातुकेषु लकारेषु शन् शपौ भवतः दीर्घो भवति। लोटि क्राम्यतु क्राम्यतात् क्राम्यतां क्राम्यन्तु, क्राम्य क्राम्यतात् क्राम्यतं क्राम्यत, क्राम्याणि क्राम्याव क्राम्याम। शपि क्रामतु क्रामतात् क्रामतां क्रामन्तु, क्राम क्रामतात् क्रामतं क्रामत, क्रामाणि क्रामाव क्रामाम। लङि अक्राम्यत् अक्राम्यताम् अक्राम्यन्, अक्राम्यः अक्राम्यतम् अक्राम्यत, अक्राम्यम् अक्राम्याव अक्राम्याम। शपि अक्रामत् अक्रामताम् अक्रामन्, अक्रामः अक्रामतम् अक्रामत, अक्रामम् अक्रामाव अक्रामाम। विधिलिंगी शनि क्राम्येत् क्राम्येतां क्राम्येयुः, क्राम्येः क्राम्येतं क्राम्येत, क्राम्येयं क्राम्येव क्राम्येम। शपि क्रामेत् क्रामेतां क्रामेयुः, क्रामेः क्रामेतं क्रामेत, क्रामेयं क्रामेव क्रामेम। सार्वधातुकेषु लकारेषु एतानि रूपाणि द्विविधानि जातानि। आर्धातुकेषु तु एकविधम् एव रूपम्। लिटि चक्राम चक्रमतु चक्रमुः इत्यादीनि। लुटि क्रमिता क्रमितारौ क्रमितारः, लिटि क्रमिष्यति क्रमिष्यतः क्रमिष्यन्ति। लोटि उक्तानि, लङि उक्तानि, विधिलिङि उक्तानि। आशीर्लिङि क्रम्यात् क्रम्यास्तां क्रम्यासुः, लुङि अक्रमीत्। अक्रमीत् इत्यत्र इट् तु सिद्ध एव, यतो हि अयं धातुः शेट् वर्तते। अनुदात्तेषु अयं पठितो नास्ति, अतः सेट् अस्ति। तथापि तत्र इड् विधानार्थं सूत्रमस्ति। तद्धि वस्तुतः नियमार्थं वर्तते। तत् सूत्रमस्ति स्नुक्रमोरनात्मने पदनिमित्ते अत्रैव इट् नियम स्वरूपं वक्ष्यति। अत्रैव इट्
सूत्रस्य अर्थः कः स्नुक्रमोः पंचम्यर्थे इयं षष्ठी स्नुक्रमोः अर्थात स्नुक्रम्भ्यां धातुभ्यां परस्य वलादेः आर्धातुकस्य इट् भवति आर्धातुकस्य इट् वलादेः इति सूत्रस्य अनुवृत्त्या अर्थो जायते बलादेः आर्धातुकस्य इट् भवति कस्य भवति बलाद्यार्धातुकस्य कस्मात् परस्य तो स्नुक्रभ्यां परस्य स्नु धातोः परस्य क्रम धातोश्च परस्य बलादेः आर्धातुकस्य इट् भवति किमर्थम् इट् विधीयते स्नु धातुः अपि सेट् वर्तते अजन्तेषु सेटः परिगणिताः सन्ति ऊ दृढिदन्तैर् यौति रुक् श्नु शिङ् स्नु नु नु छु शुडिंग श्रीभि ब्रिंग ब्रिम भ्यां च ब्रिंग ब्रिय भ्यां च विनयिकाचो जन्तेषु नियताः स्मृताः ये परिगणिताः ते अनुदात्ताः न सन्ति तेभ्यः भिन्नाः अन्ये सर्वे अजन्ताः सन्ति अनुदात्ताः अनिट्काः तो अयं तु सेट् केषु पठितः स्नु धातुः स सेट् वर्तते आर्धातुकस्य बलादेः इत्यनेनैव इडागमः सिद्धः एवं क्रम धातुरपि हलन्तेषु अनुदात्ताः ये अनिट्काः धातवः ते पठिताः सन्ति तेषु पठितेषु अयं क्रम मकारान्तेषु नागच्छति मकारान्तेषु ये पठिताः सन्ति तेषु क्रम वर्तते क्रम धातुः पाठः अस्ति स्मर्यन्ते मकारान्तेषु के धातवः पठिताः सन्ति अनुदात्त कारिकासु यभरभलभ भकारान्ताः सन्ति यभरभलभ इत्यनन्तरं मकारान्ताः आगच्छन्ति यभरभलभ गम नम यमो रमिः मकारान्तेषु गम धातुः अनिट् वर्तते नम धातुः अनिट् वर्तते गम नम यम यम धातुः रम धातुः गम नम यमो रमिः तत्र क्रम धातुस्तु नास्ति अतः अयम् अनुदात्तो नास्ति सेट् अस्ति तर्हि आर्धातुकस्य बलादेः इत्यनेनैव इडागमः सिद्धः पुनः किमर्थम् इदं सूत्रम् उच्यते अत्रैव इट् नान्यत्र नियमार्थम् इदं स्नुक्रमोः अनात्मने पद निमित्ते अत्रैव अर्थात अनात्मने पद निमित्ते एव इट अर्थात आत्मने पद निमित्ते न आत्मने पदस्य निमित्तम् आत्मने पद निमित्तम् अनात्मने आत्मने पद निमित्तस्य अभावः अनात्मने पद निमित्तम् तत्रैव अनात्मने पद निमित्ते सत्येव इड भवति अर्थात आत्मने पद निमित्ते सति इट न भवति तत्र निषेधार्थम् इदं सूत्रम् कुत्र निषेधार्थम् यत्र आत्मने पद निमित्तम् अस्ति किमस्ति आत्मने पद निमित्तम् भावे लकारे आत्मने पदं भवति कर्मणि लकारे आत्मने पदं भवति भाव कर्मणोः इति सूत्रेण कर्म कर्तरि लकारे आत्मने पदं भवति कर्म व्यतिहारे आत्मने पदं भवति एतानि सन्ति आत्मने पद निमित्तानि किंच क्रम धातोः धात्वर्थ निमित्तकानि अपि आत्मने पद रूपाणि भवन्ति वृत्ति सर्ग तायनेषु क्रमः इत्यादिभिः कैश्चित् सूत्रैः क्रम धातोः आत्मने पदं विहितम् अस्ति वृत्तौ अर्थे सर्गे अर्थे तायने अर्थे क्रम धातोः आत्मने पदं भवति वृत्त्यादयः अर्थाः आत्मने पद निमित्तभूताः सन्ति
तेषु निमित्तेषु सत्सु न भवति इडागमः तत्र निषेधार्थम इदं सूत्रम्। अत्र तु कर्तरि लकारे वृत्त्यादि अर्थ भिन्ने अर्थे पाद विक्षेपे अर्थे धातु परस्मै पद पदी अस्ति। अत्र आत्मनेपद निमित्तं नास्ति, अतः अत्र तु भविष्यति अक्रमीति इत्यत्र। किन्तु यदा भावे कर्मणि वा लकारो भविष्यति तदा आत्मनेपद निमित्तस्य सत्वात् तत्र न भविष्यति। यथा प्रश्नोष्यते जलेन, अत्र भावे लकार, अतः अत्र इडागमो न भवति। अनेन नियमेन इडागमो निषिध्यते। प्रक्रंस्यते कर्मणि लकारे इडागम निषेधार्थम इदं सूत्रम्। तो तर्हि लुङि लकारे क्रम धातुः रूपं भवति अक्रमीत्। क्रम धातुः लुङि, लुङ स्थाने प्रथम पुरुषैक वचने तिपि, अडागमे शपं बाधित्वा चलौ, चलेः स्थाने सिचि, सिचः इडागमे। अनेनैव सूत्रेण क्रियताम् नियम कर्त्रा। इडागमे तेः इकारस्य लोपे तकारस्य अप्रिक्त संज्ञायां तस्य अस्ति सिचो प्रिक्ते इति ईडागमे इट इति इति सलोपे इकारस्य च द्वयोः स्थाने सवर्ण दीर्घे वर्ण सम्मेलने अक्रमीत इति रूपम्। अक्रमीत अक्रमिष्टाम अक्रमिषुः, अक्रमीः अक्रमिष्टम अक्रमिष्ट, अक्रमिषम अक्रमिष्व अक्रमिष्म। एवं लृङि लकारे अक्रमिष्यत अक्रमिष्यताम अक्रमिष्यन् अक्रमिष्यः अक्रमिष्यतम अक्रमिष्यत अक्रमिष्यम अक्रमिष्याव अक्रमिष्याम। क्रमधातोः रूपाणि उक्तानि। भवतु अद्य अत्रैव पाठविरामो विधेयः। ओम शान्ति शान्ति शान्ति।